मन्यवौतोत एकवे नमः बाहुभ्याम् उदते नमः जाते शिवा तनूरघोर पापकाशिनीलयानसमानन्दमय गिरिशन्ताभिचाकशे जामिषङ्गिरिशन्तः सेविभगतये शिवाङ्गिर्ग्रां कुरु माहि पुंसि पुरुखं जगतः शिवीनवदशा त्वा गिरिशा चापदामसि जतानः शवमिदग्रगुं सुमना असतः वोच अधिवक्ताः समोदद्यो विककः अयो च सर्वाञ्जं भयं सर्वा च जातु धान्यो धराचि पराशुवः असोजताम्रो अरुणौत प्रभुषु मङ्गलाः ये च नघो रुद्रा अभितो दिक्षुदाः सहस्रशो वैशाखुहेडैमाहे असोज्यो वसर्वति नीलग्रीवो विलोहितः उतानङ्गो वा अदृशन्नदृशन्नुदाहार्य सदृशो मृडयातिनः नमो सुनीलग्रीवाय सहस्राक्षाय मीडुषे अतो ज्येष्ठनानोऽहं तेभ्यो तरन्नमः प्रमुञ्चलन्वनजमुहयोराग्न्योर्याम् जास्तुते हस्तैकवः पराता भगवोप विजयन्धनो कपर्दिनो विशल्यो बाणवान् उतः अनीसन्न च जायिगवः पुरुषनिगङ्गतिः जाते हेतिर्मीलुस्तमहते बभूवते धनुः अयास्मान् विश्वतस्त्वमक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् वृणक्विश्वतः अथो जयसुवारे अस्वन्निदेहितम् अवतत्यगुं सहस्राक्षसदेशुरे निषेजल्यानां शिवो न सुमना भव नमस्तायुधायाय नादताय धृष्णवे उभाभ्यां मुदते नमः बाहुभ्यां तव धन्वने मानो महान्तमुतमानर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानो भजे पितरमोदमानः श्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुतिमानो गोकुमानो अश्वेश्वरीरिखः मानो वीरा रुद्रभामिनो हरिरेहविमन्दः हवामहे नमो हिरण्यबाहवे सेनान्येलिकाञ्जपतये नमो नमो ऋषेभ्यो हरिकेशेभ्यः वसूनां पतये नमो नमः सपिञ्जराय द्विखीपतिमतीनां पतये नमो नमः हरिकेशाय पवीदिने पुष्टानां पतये नमो नमः बबलुषाय व्याधिनीनां पतये नमो नमो भवशेतये जगतां पतये नमो नमो रुद्राय तायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यैवनानां पतये नमो नमो रोहिताय विघ्नानां पतये नमो नमो भुवन्तये वायुस्कृतायोखदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्वाग्रन्दयदेवतीनां पतये नमो नमः कृष्णाय तया धावते सत्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निगङ्गिणे ककुवाय सेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणा युधिमतेकस्कराणां पतये नमो नमः शिक्रायभ्यो जिगागुंशभ्यो विष्णुतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरेभ्यो गृन्दानां पतये नमः नमोऽस्मिकिरे गिरिधराय कुरुञ्चानां पतये नमो नमः दिग्मद्भ्यो धन्वाय विशवो नमो नमः आतनमानेभ्यः प्रतिदधानेभ्यः शवो नमो नमः आयुषभ्यो सद्वशवो नमो नमः वृषिभ्यो दिग्वशवो नमो नमः शवद्भ्यो जाग्रद्भ्यो नमो नमः शयानेभ्यः आसीनेभ्यः शवो नमो नमो नमस्तेभ्यो धाविभ्यो नमो नमः शवाभ्यः शवापतिभ्यो नमो नमः शभ्यो शवपतिभ्यो नमो नमो आद्यादिनीभ्यो विविदन्तिभ्यो नमो नमः उग्णाभित्रिपुंहदीभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यो नमो नमः
घृतभ्यो घृतपतिशवो नमो नमः विरूपेभ्यो विषरूपेभ्यश्च वो नमो नमः सेनाभ्यो सेनानिभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमः शरद्भ्यो संग्रहितेभ्यश्च वो नमो नमो महद्भ्यो अर्हभ्यश्च वो नमः नमस्तघोरधकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्माणेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः शनिभ्योऽग्निभ्यश्च वो नमो नमः सभ्यः शबदिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च तपतये च नमः नीलग्रीवाय श्रीकण्ठाय च नमः कपर्दिने च विबुधकेशाय च नमः सहस्राक्षाय च धन्वने च नमो गिरीशाय च जिवेशाय च नमः नीलश्रमाय च मुदे च हस्वाय वामनाय च नमो च वृषेशे च नमो वृधे च वृधाय च नमः ग्राय च प्रथमाय च नमः शिवेशाय च नमः शीघ्राय च वीर्याय च नमः ऊर्व्याय च वैश्वन्याय च नमो नादीयाय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च बलजाय च नमो मध्यमाय च पल्लव्याय च नमः जव्याय च पुण्याय च नमः सौम्याय च सर्व्याय च नमो जाम्याय च सेम्याय च नमः श्लोक्याय च वशून्याय च नमः ऊर्जाय च खल्याय च नमो वैन्याय च कक्षाय च नमः सर्वाय च सर्वाय च नमः सुगेणाशासुरथाय च नमः शूराय च वभेदिने च नमो विलमिने च कवचिने च नमः वर्मिणे च वरुधिने च नमः श्रोताय च सुरसेनाय च नमो धुन्दुभ्याय च हन्याय च नमो विष्णवे च वर्मिषाय च नमो निखङ्गिणे च पुनीतर्मये तीक्ष्णे खायुधाय च नमने च नमः सायुधाय च नमने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमः नादेयाय च वैसन्ताय च नमः कूप्याय च विट्याय च नमः विग्रहाय च दप्याय च नमः मेद्याय च विद्युत्याय च नमः वर्ख्याय च वर्ख्याय च नमः वात्याय च रेख्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय नमस्ताम्राय च नमः संगवे च वसुवते च नमः उग्राय च भीमाय च नमः ग्रीवधाय च दूरीवधाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः परतरणाय च उत्तरणाय च तीर्थाय च कुल्याय च नमः सत्याय च भैन्याय च नमः सिकत्याय च प्रभाज्याय च नमः की गोंशीलाय च क्षणाय च नमः कपर्दिने च पुलस्ते च नमः हिरण्याय प्रभृत्याय च नमः व्रज्याय च घोस्ताय च नमः तल्पाय च हृदयाय च निमित्ताय च नमः काट्याय च गुरिष्ठाय च नमः शुकत्याय च नमः हरित्याय च नमः पाकुशभ्याय च रस्याय च नमः लोप्याय च लोप्याय च नमः ऊर्म्याय च सूर्वाय च नमः पर्णाय च पर्णसदाय च नमः गुरुमाणाय च विघ्नते आखिदते च परिकिदते च नमः एकगुरुधनकृतश्च वो नमो नमो वह किरिकेभ्यो देवानाहृतेभ्यो नमो विचिन्वत्केभ्यो नमो विचिन्वत्केभ्यो नमः आनिहृतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानामीहां पशूनां माभेर्मारोमोजनः किञ्चनां मत इमा रुद्राय तव शेखपर्दिने स्वजीराय प्रभरामहे मतिः यथा समुपदे च दुःपदे विश्वङ्कुष्ठं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवातनुः शिवा विश्वाहा भेगजे शिवार्तस्य भेगजे तया नो मिडजीवसे परिनुद्रश्य हे तिर्वणक्तुते परिकृष्य दूर्मतिर्घायुः अवस्थिराम घवस्तनुस्तो मीडस्तो कायतनयाय मीडुष्टमशिवतम शिवो नः सुमनाभव परमे वृक्षाय धन्निधाय कृतिं वशान आचर पिनाकं बिभ्रतागहि विकीरुद्रबिलोत नमस्तेऽस्तु भगवः जास्ते सहस्रगुं हेतयो न वस्मताः सहस्राणि सहस्रताहो बाहुस्तव हेतयः तासामिशानो भगवः प्राचीनामुखागतिः असङ्ख्यातः सहस्राणि यदा भूम्यां तेखागुं सहस्रयोजनेव धनवान् धनमसि अस्मिन् महन्तरिक्षे भवाधिते खागुं सहस्रयोजनेव धनवान् धनमसि नीलग्रीवाः शचिकण्ठा दिवगुं ऋतुपर्षिताः तेखागुं सहस्रयोजनेव धनवान् धनमसि नीलग्रीवाः शचिकण्ठाः सर्वाद समाचराः तेखागुं सहस्रयोजनेव धनवान् धनमसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रयोजनेव धनवान् धनमसि जे भूतानामधिपतियो विशिखासः कपतिनः तेखागुं सहस्रयोजनेव धन्वानि तन्मसि तेखागुं सहस्रयोजनेव धन्वानि तन्मसि तीर्थानि प्रचिरन्ति शिखास्तानि खङ्गिणः तेखागुं सहस्रयोजनेव धन्वानि तन्मसि
खुविविदन्ति पात्रे खुविवितो जनान्ना ते सहस्रयोजने वदन्मानि तन्मषे जयेतावन्त च भूया गुंसस्य दिशो रुद्रावितस्तिरे ते खागुं सहस्रयोजने वदन्मानि तन्मषे नमोऽस्तु रुद्रेभ्यो जेनिविजेघाम्बरे गमिगवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर् दशोधीचीर् दशो ध्रुवाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्मो दशनो दुष्टितमीखाञ्जं वेदतमः नमोऽस्तु द्रेभ्यो जेन्दर्क्षे जेकां वातमिकवः तेभ्यो दश प्राचीर् दश दक्षिणा दश दशोधीचीर् दशो ध्रुवाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्मो दशनो दुष्टितमीखाञ्जं वेदतमः नमो रुद्रेभ्यो जे पृथिव्यां जेहामन्नमिकवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर् दशोधीचीर् दशो ध्रुवाः तेभ्यो नमो अस्तु ते नो वन्तु मृडयन्तु ते जयन्तु देयोदिष्टमेकाञ्जमभेद्वम् शिवकाशे काशे शिव शिव त्राय मां पार्वतीनाथ सर्वपापो हरो भवः कालहर कष्टहर दुःखहर दारिद्र्यहरः सर्वपापो हरो भवः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्